सर्वेभ्यो नमो नमः। ईपीजी पाठशालायाम् अत्र भवतां समेषां स्वागतं सुस्वागतम् अभिनन्दनं च। अहं विष्णुपद महापात्रो अस्मि। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्याय वैशेषिक विभागे सहाचार्य रूपेण कार्यरतो अस्मि। मत्कृते निर्धारित पाठ्यग्रन्थ विद्यते न्याय सिद्धांत मुक्तावल्याः प्रत्यक्षखण्ड। तत्र प्रत्यक्षखण्डे ये विद्यमानाः पदार्थाः सन्ति तेषां पदार्थानां स्वरूपं स्वीकृत्य अस्माभिः पूर्वं मंगलवाद विषयिणी चर्चा उपस्थापिता। एवंच ईश्वरस्य अस्तित्वे नैयायिकैः यत् प्रमाणं प्रदर्शितं तत्र च विश्वनाथ पंचानन भट्टाचार्यस्य यत् अभिमतं विद्यते तन्मतमपि अत्र पूर्वपाठ्ये अस्माभिः प्रकाशितं। परन्तु समेषां दार्शनिकानां यद् लक्ष्यं भवति तच्च लक्ष्यं धर्म अर्थ काम मोक्षाख्य पुरुषार्थ चतुष्टये मोक्षस्यैव प्रधानतया तस्यैव अत्र लक्ष्यत्वेन प्राय सर्वैः दार्शनिकैः स्वीक्रियते। तत्र लक्ष्य विषये दार्शनिकानां विवादाभावेपि लक्ष्य साधन विषये तु अस्ति महान् मतभेदः। यद्वा भवतु न्याय वैशेषिक प्रस्थाने पदार्थानां तत्त्वज्ञानात् एव मुक्तिर्भवति इति प्रसिद्धं विद्यते। एवंच तत्र न्याय प्रस्थाने सूत्रकारैः अक्षपाद गौतमैः आदौ तु षोडश पदार्थानाम् उल्लेखः कृतः। तथा च सूत्रं विद्यते प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांतावैव तर्क निर्णयवाद जल्प वितंडाहित्वाभास छलजाति निग्रह स्थानानां तत्त्वज्ञाना निःश्रेयसाधिगमः। तत्र प्रमाणादि षोडश पदार्थानां तत्त्वज्ञानात् निःश्रेयसस्य प्राप्तिर्भवति इति नैयायिकैः यथा सूचितं तथैव वैशेषिकैरपि तथैव उपपादितं। कणाद महोदयैः स्वसूत्रे अर्थात वैशेषिक सूत्रे तैः उपपादितं धर्म विशेष प्रसूतात् द्रव्य गुण कर्म सामान्य विशेष समवायानां पदार्थानां साधर्म्य वैधर्म्याभ्यां तत्त्वज्ञानात् निःश्रेयसमिति। एतेन ज्ञायते नैयायिकैः यत् षोडश पदार्थवादः स्वीकृतः तेषां षोडश पदार्थानां वैशेषिकाभिमत पदार्थेषु अंतर्भावात् नैयायिकानामपि तत्र विमति नास्ति इति मुक्तावलिकारैः उद्घोषितम्। तथा च तैः प्रतिपादितम् एते च पदार्थाः वैशेषिकनये प्रसिद्धा नैयायिकानामपि अविरुद्धा इति। तत्र इदमपि अवधातव्यम् वैशेषिक सूत्रकारैः साक्षात् अभाव पदार्थस्य उल्लेखः न कृतः सूत्रे। तत्र षड् भाव पदार्थानामेव तैः उल्लेखः कृतः। परन्तु वैशेषिक सूत्र ग्रंथस्य नवम अध्यायस्य प्रथमान्निके सूत्रचतुष्टयेन तैः चतुर्विधानाम् अभावानां तु उल्लेखः कृत इति। परवर्तिभिः वैशेषिकैः अभाव पदार्थम् आहत्य वैशेषिक प्रस्थाने सप्त पदार्थाः प्रसिद्धाः इति तैः उद्घोषितम्। तथा च प्रतियोगी निरूपणाधीनम् अभाव निरूपणं भवति इति धिया तत्र आदौ प्रतियोगी भूतानां पदार्थानां द्रव्य गुण कर्म सामान्य विशेष समवायानां पदार्थानाम् आदौ उल्लेखः विद्यते। एवंच प्रतियोगी ज्ञानानन्तरं तु अभावस्य ज्ञानं भवति वा अभाव ज्ञानं सुकरं भवति इति धिया तदनन्तरं तु अभाव पदार्थस्य उल्लेखः विद्यते। एतद्विषयिणी चर्चा तु अस्माभिः पूर्वस्मिन् पाठ्यक्रमे उपस्थापिता। सम्प्रति तु सप्त पदार्थेषु विशेषतः द्रव्य पदार्थम उररीकृत्य गुण पदार्थम उररीकृत्य एवंच कर्म पदार्थम उररीकृत्य तस्य चर्चा अत्र उपस्थाप्यते। तत्र अविधेयत्वं पदार्थत्वम् इति पदार्थ सामान्य लक्षणं वैशेषिकैः नैयायिकैश्च स्वीक्रियते। स च पदार्थः कतिविधः इति जिज्ञासायां मुक्तावलिकारे आदौ उद्घोषितं द्रव्यं गुणस्तथा कर्म सामान्यं सविशेषकं समवायस्तथा भाव पदार्थः सप्तकीर्तिता इति।
एतेन ज्ञायते द्रव्य गुण कर्म सामान्य विशेष समवाय अभाव भेदात् पदार्थः सप्तविधः। तेषु सप्तपदार्थेषु प्रथम पदार्थ भवति द्रव्यम्। तदर्थं तै आदौ द्रव्य पदार्थस्य लक्षणम् अनुक्त्वा विश्वनाथ पंचानन भट्टाचार्यैः आदौ द्रव्यस्य विभागः प्रदर्शितः। खित्यप्तेजो मरुद्व्योम कालदिग्देहिनो मनः द्रव्याणि। एतेन ज्ञायते विश्वनाथ पंचानन भट्टाचार्यैः तत्र द्रव्यस्य विभाग एव अत्र प्रदर्शितः, परन्तु लक्षणं नैव प्रदर्शितम्। तत्रापि न्यूनत्वम् अस्ति इति वक्तुं न शक्यते। कुतः चेत् ग्रन्थान्तरे तु द्रव्यस्य लक्षण प्रतिपादनात्। तत्र एवमपि अवधातव्यं सामान्य ज्ञानमन्तरा विशेष जिज्ञासा अनुदयात् आदौ सामान्य लक्षणं वक्तव्यं, तदनन्तरं तु तस्य विभागः अत्र प्रदर्शनीयः। तर्हि द्रव्यस्य किं सामान्य लक्षणम् इति जिज्ञासायाम् आचार्यैः उच्यते गुणाश्रयत्वं द्रव्यत्वम्। ये 24 संख्याकाः गुणाः विद्यन्ते तेषां गुणानाम् आश्रयभूतं यत् तत्त्वं भवति तत् द्रव्यमेव भवति। परन्तु तत्र गुणानाम् आश्रयः द्रव्यं भवति केन सम्बन्धेन इति जिज्ञासायाम् उच्यते। यदि सम्बन्धस्य तत्र उल्लेखः न क्रियते तर्हि कालिकसम्बन्धेन गुणानाम् आश्रयत्वं कालेऽपि गच्छति। तदर्थं तत्र अतिप्रसक्तिवारणाय समवायसम्बन्धेन गुणाश्रयत्वं द्रव्यत्वमिति द्रव्यसामान्यलक्षणं वक्तव्यम्। यतोहि गुणगुणिनो सम्बन्धः समवायः। एवञ्च पञ्चकर्माणि प्रसिद्धानि सन्ति न्यायवैशेषिकतन्त्रे। अतः कर्माश्रयत्वमपि द्रव्यसामान्यलक्षणं वक्तुं शक्यते। कर्मणां तु आश्रय द्रव्यमेव भवति, तदपि समवायसम्बन्धेन। अतः समवायसम्बन्धेन क्रियावत्वं द्रव्यसामान्यलक्षणमिति वक्तुं शक्यते। एतेन ज्ञायते समवायसम्बन्धेन गुणाश्रयत्वं समवायसम्बन्धेन क्रियाश्रयत्वमिति द्रव्यलक्षणं यद् भाषितं विद्यते तल्लक्षण स्वीकारे उत्पन्नं द्रव्यं क्षणं निर्गुणं निष्क्रियं च तिष्ठति इति न्यायेन उत्पन्न अवस्थायां द्रव्याणां निर्गुणत्वात् निष्क्रियत्वाच्च तत्र गुणाश्रयत्वाभावात् क्रियाश्रयत्वाभावाच्च भवति अव्याप्ति। तदव्याप्ते परिहारार्थं गुणाश्रयत्वं क्रियाश्रयत्वमिति लक्षणम् उपेक्ष्य समवायिकारणत्वं द्रव्यस्य सामान्य लक्षणम् अस्माभिः स्वीक्रियते। यतोहि समवायिकारणत्वं केवलं तु द्रव्येव भवति। अतः उक्तं च कारिकावलिकारैः समवायिकारणत्वं द्रव्यस्य यदि विज्ञेयं गुणकर्ममात्रवृत्ति ज्ञेयम् अथाप्य असमवायि हेतुत्वम्। एतेन ज्ञायते असमवायिकारणता तु गुणे तिष्ठति कर्मणि च तिष्ठति, परन्तु समवायिकारणता केवलं द्रव्येव तिष्ठति इति समवायिकारणत्वं द्रव्यसामान्यलक्षणमिति वक्तुं शक्यते। यदि च अस्माभिः प्रशस्तपादभाष्यम् इत्यादिकम् अवलोक्यते तत्र किं प्राप्यते, तत्र सर्वं तु जातिघटितं लक्षणं विद्यते। अतएव द्रव्यत्व जातिमत्वमपि द्रव्यसामान्यलक्षणं वक्तुं शक्यते। एतेन ज्ञायते समवायिकारणत्वं द्रव्यत्व जातिमत्वं वा द्रव्यस्य सामान्यलक्षणं फलितं भवति। तच्च द्रव्यं न्यायवैशेषिकप्रस्थाने तु नवप्रकारकं भवति। पृथ्वी जल तेज वायु आकाश काल दिग् आत्मा मनोभेदात्। परन्तु यद् द्रव्यस्य लक्षणम् अस्माभिः उपपादितं तत्र द्रव्ये द्रव्यत्व जाति अस्ति इत्यत्र किं मानम् इति जिज्ञासायां तत्र मुक्तावलिकारे उच्यते न हि प्रत्यक्षेन गृह्यते घृतजतु प्रभृतिषु द्रव्यत्वाग्रहात्। अर्थात द्रव्ये या द्रव्यत्व जाति विद्यते सा जाति न हि प्रत्यक्ष प्रमाणेन गृह्यते, यतोहि घृतजतु प्रभृतिषु द्रवत्वं गृह्यते न तु द्रव्यत्वम्। अतः प्रत्यक्ष प्रमाणेन द्रव्यत्व जाति सिद्धि भवितुं नार्हति। तर्हि केन प्रमाणेन द्रव्यत्व जाति अस्ति इति वक्तुं शक्यते इति जिज्ञासायाम् उच्यते लक्षण प्रमाणाभ्यां हि वस्तुसिद्धि इति न्यायम् अस्माभिः स्वीक्रियते। अतः अत्र प्रत्यक्ष प्रमाणाभावेपि अनुमान प्रमाणेन द्रव्यत्व जाति साधयितुं शक्यते। तत्र
द्रव्यत्व जाति सद्भावे यद अनुमानम प्रदर्शितम मुक्तावलिकारे तदित्थम विद्यते कार्य समवाय कारणतावच्छेदकतया संयोगस्य विभागस्य वा समवाय कारणतावच्छेदकतया द्रव्यत्व जाति सिद्धेति इति मुक्तावलिकारे ही उद्घोषितम। अर्थात कार्य समवाय कारणतावच्छेदकतया द्रव्यत्व जाति सिद्धिर्भवति, संयोग समवाय कारणतावच्छेदकतया द्रव्यत्व जाति सिद्धिर्भवति, उतवा विभाग समवाय कारणतावच्छेदकतया द्रव्यत्व जाति सिद्धिर्भवति इति। तत्र इदं चिन्तनीयं यदि कार्य समवाय कारणतावच्छेदकतया द्रव्यत्व जाते सिद्धिर्भवति तर्हि तत्र अनुमानस्य आकारः कीदृशः भवति। तदर्थमपि उच्यते तत्र किं भवति समवाय कारणता द्रव्ये तिष्ठति असमवाय कारणता गुणे कर्मणि च तिष्ठति इति तर्हि समवाय कारणस्य किं लक्षणम्। अस्माभिः श्रूयते यत् समवेतं कार्यम् उत्पद्यते तत् समवायी कारणम्। अर्थात कपाले घट समवाय संबंधेन उत्पद्यते अतः कपाल समवेतं यत् कार्यं घट कार्यम् उत्पद्यते अतः घट कार्यं प्रति कपालं समवायी कारणं भवति। एतादृशं लक्षणं शास्त्रे विद्यते। तथैव समवाय संबंधेन कार्यं प्रति तादात्म्य संबंधेन यत् कारणं भवति तदपि समवायी कारणं भवति। अर्थात समवाय संबंधेन कार्यं प्रति घट कार्यं प्रति कारणं किं भवति कपालं कारणं भवति। तर्हि कपाले या कारणता अस्ति तत्रापि द्रव्य तादात्म्य संबंधेन तिष्ठति। कुतः चेत् स्वस्मिन् तादात्म्य संबंधेन एव तिष्ठति। यत्र तु अवयवावयभावो विद्यते तत्र तु समवाय संबंधः, परन्तु स्वस्मिन् तिष्ठति तत्र कीदृश संबंध इति जिज्ञासायां नैयायिकैः तादात्म्य संबंधः उच्यते। अर्थात समवाय संबंधेन घटकार्यं प्रति तादात्म्य संबंधेन द्रव्यं कपाले स्थित्वा एव कपाल रूप कारणं घटं जनयति इति कृत्वा तत्र द्रव्यस्य कारणत्वं तादात्म्य संबंधेन स्वीक्रियते। यतोहि कपालमपि द्रव्यं भवति तर्हि द्रव्यं तादात्म्य संबंधेन तिष्ठति इति कृत्वा समवाय संबंधेन घटकार्यं प्रति कारणं द्रव्यं यत् कारणं भवति तत् तादात्म्य संबंधेन भवति। अतएव समवाय संबंधावच्छिन्न कार्यत्वावच्छिन्न कार्यता निरूपित तादात्म्य संबंधावच्छिन्न द्रव्यनिष्ठा या कारणता सा किंचित धर्मावच्छिन्ना कारणतात्वात् घटनिष्ठ कार्यता निरूपित कपालनिष्ठ कारणतावत्। अत्र कारणतात्व हेतुना किंचित धर्मावच्छिन्नत्वं साध्यं साधयितुं शक्यते उपर्युक्त पक्षे। अर्थात समवाय संबंधावच्छिन्न कार्यत्वावच्छिन्न या कार्यता तादृश कार्यता निरूपिता या कारणता सा कारणता तादात्म्य संबंधावच्छिन्ना द्रव्यनिष्ठा भवति। तत्र किंचित धर्मावच्छिन्नत्वं विद्यते कारणतात्वात्। यथा घटं कार्यं भवति तादृशं कार्यं प्रति कपालं समवायी कारणं भवति तर्हि समवायी कारणता कपाले तिष्ठति तर्हि कपालं कीदृश धर्मावच्छिन्नं भवति इति कृत्वा तत्र कपालत्वावच्छिन्नं यथा भवति तथैव समवाय संबंधेन कार्यं प्रति द्रव्यस्य यत् तादात्म्य संबंधेन कारणं भवति तदपि द्रव्यं द्रव्यत्वावच्छिन्नं भवति। अतः यादृश धर्मावच्छिन्न भवति तादृश धर्म एव तस्य अवच्छेदको भवति। अतएव स च धर्मः द्रव्यत्वरूप धर्मः अत्र अवच्छेदको भवति। अतएव द्रव्यत्व जाति एव सिद्धिर्भवति। एतेन ज्ञायते समवाय संबंधावच्छिन्न कार्यत्वावच्छिन्न कार्यता निरूपित तादात्म्य संबंधावच्छिन्न द्रव्यनिष्ठा कारणता किंचित धर्मावच्छिन्ना कारणतात्वात् अत्र तु कारणतात्व हेतुना किंचित धर्मावच्छिन्नत्वं साध्यं तादृश द्रव्यनिष्ठ कारणतायां साध्यते साधयितुं शक्यते। एवंच यथा कार्यसमवाय कारणतावच्छेदकतया द्रव्यत्व जाति सिद्धिर्भवति तथैव संयोग समवाय कारणतावच्छेदकतयापि द्रव्यत्व जाति सिद्धि भवितुम् अर्हति। कुतः इति चेत् संयोगं प्रति हस्तद्वय संयोगं प्रति तु हस्तस्य समवायी कारणम् एवंच हस्तक्रियाया असमवायी कारणत्वम् अस्माभिः स्वीक्रियते। तर्हि संयोग रूप कार्यं प्रति हस्तस्य यत् कारणता विद्यते तत्र हस्ते द्रव्यं तादात्म्य संबंधेन तिष्ठति यतोहि हस्तस्यापि द्रव्य रूपत्वात्। अतः समवाय संबंधावच्छिन्न संयोगत्वावच्छिन्न संयोगनिष्ठ कार्यता निरूपित
तादात्म्य संबंधावच्छिन्ना द्रव्यनिष्ठा कारणता किंचित धर्मावच्छिन्ना कारणतात्वात् एतादृशानुमानेनापि तत्र द्रव्यत्वजातेः सिद्धिर्भवितुम् अर्हति। एवञ्च विभागं प्रति अपि हस्तद्वय विभागं प्रति च हस्तस्य समवायिकारणत्वात् हस्ते द्रव्यस्य तादात्म्य संबंधेन विद्यमानत्वात् तत्रापि इदं वक्तुं शक्यते समवाय संबंधावच्छिन्न विभागत्वावच्छिन्न विभागनिष्ठ कार्यता निरूपित तादात्म्य संबंधावच्छिन्न द्रव्यनिष्ठा कारणता किंचित धर्मावच्छिन्न कारणतात्वात् एतादृशानुमानेनापि द्रव्यत्वजाति सिद्धिर् भवितुम् अर्हति। अनेन ज्ञायते विश्वनाथ पंचानन भट्टाचार्यैः कार्यसमवायिकारणतावच्छेदकतया संयोगस्य समवायिकारणतावच्छेदकतया विभागस्य वा समवायिकारणतावच्छेदकतया द्रव्यत्वजाते सिद्धि इति यत् प्रपंचितं तेन अनुमानेनापि अस्माभिः द्रव्यत्वजातिं साधयितुं शक्यते। तर्हि द्रव्यलक्षणम् अस्माभिः प्रतिपादितं द्रव्यत्वजाति सिद्धौ अनुमानमपि प्रदर्शितं। तच्च द्रव्यं पृथ्वी जल तेज वायु आकाश काल दिग् आत्म मनोभेदात् नव प्रकारकं भवति। तदुपरि आक्षिपन्ति मीमांसकाः एतद् अतिरिच्य तमसोपि द्रव्यत्वं कुतो नाभ्युपेयते नैयायिकैः। यतोहि भट्टप्रस्थाने तमसो अतिरिक्त द्रव्यत्व स्वीकारात् तत्र नैयायिकैः यद् लक्षणं द्रव्यस्य प्रतिपादितं तल्लक्षणमपि तत्र संगच्छते। गुणाश्रयत्वं क्रियाश्रयत्वम् इति लक्षणं न्यायवैशेषिकैः तत्र प्रतिपादितं। तमसि नीलरूपस्य विद्यमानत्वात् क्रियावत्वस्य च विद्यमानत्वात् गुणाश्रयत्वं क्रियाश्रयत्वम् इति द्रव्यलक्षणं तत्र संगच्छते। अतः तमसो द्रव्यत्वमपि स्वीकार्यमिति भाट्टमीमांसकानाम् आशयः विद्यते। यतोहि तत्र प्रमाणमपि प्रस्तौति तत्र वल्लभाचार्य न्यायलीलावत्यां तमा खलु चलन्नीलं परापरत्व विभागवत् प्रसिद्ध द्रव्य वैधर्म्यात् नवभ्यो भेत्तुम् अर्हति। एतेन ज्ञायते नीलं तमश्चलति इति प्रतीत्या अस्माभिः वक्तुं शक्यते नीलरूपाश्रयत्वस्य क्रियाश्रयत्वस्य च तत्र तमसि विद्यमानत्वात् तमसः द्रव्यांतरत्वम् अवश्यं स्वीकार्यम्। यतोहि भवद्भिः यत् प्रकारकं यादृशं द्रव्यं स्वीकृतं तेषु द्रव्येषु तमसो अंतर्भावयितुं नैव शक्यते। कुतः इति चेत् तत्र पृथ्वी जल तेज वायु आकाश काल दिगात्म मनोभेदात् यानि नवद्रव्याणि स्वीकृतानि सन्ति तत्र पृथिव्यां गन्धः अस्ति। यतोहि गन्धवत्वं पृथिव्या लक्षणं भवति। तर्हि गन्धस्य समवाय सम्बन्धेन पृथिव्यां सत्त्वात् तमसि च गन्धस्य अभावात् पृथिव्यां तमसो अंतर्भावयितुं नैव शक्यते। जले च स्नेहगुणस्य विद्यमानत्वात् अभास्वर शुक्लरूपस्य विद्यमानत्वात् शीतस्पर्शस्य च विद्यमानत्वात् जलस्य यद् लक्षणं शीतस्पर्शवत्वम् इति यद् वैशेषिकैः स्वीकृतं तादृशं लक्षणं तु तमसि नैव संगच्छते। कुतः चेत् तमसि स्नेहस्य अभावात् शीतस्पर्शस्य अभावात् एवञ्च तत्र अभास्वर शुक्लरूपस्य अभावात् तमसि ये गुणाः सन्ति जले च ये गुणाः सन्ति अनयो वैधर्म्यात् जले तमसो अंतर्भावयितुं नैव शक्यते। तेजसि उष्णस्पर्शस्य विद्यमानत्वात् तमसि च स्पर्शाभावात् न तेजसि तमसो अंतर्भावः। वायु आकाश काल दिग आत्मना मनोरूप द्रव्याणां तु निरूपवत्वात् एवञ्च अंधकारस्य तमोभूत द्रव्यस्य रूपवत्वात् नीलरूपाश्रयत्वात् न तेषु अंतर्भावः। अतएव तमसो पृथक् द्रव्यत्वं नीलाश्रयत्वेन प्रतीत्या क्रियाश्रयत्वेन च प्रतीत्या अस्य अंधकारस्य पृथक् द्रव्यत्वं भाट्टप्रस्थाने हि साधितं विद्यते। तद् अपाकरणाय नैयायिकैः उच्यते तमसो अतिरिक्त द्रव्यत्वं नास्ति। कुतः इति चेत् तमसि
यद रूपवत्वं प्रतीयते क्रियावत्वं च प्रतीयते तद भ्रमात्मकम् एव। कुत इति चेत् भवद्भिः किं प्रतिपादितं नीलाश्रयत्वस्य विद्यमानत्वात् क्रियावत्वस्य च विद्यमानत्वात् तमसो द्रव्यांतरत्वम् अस्ति इति यत् प्रतिपादितं तन्न युक्तम्। कुत इति चेत् तत्र किं भवति, तमः द्रव्यं न द्रव्यांतरम् अपितु आलोकाभावरूपम् एव। यतो हि आलोकसद्भावे अंधकारस्य प्रतीति भवितुं नार्हति। तदर्थं मुक्तावलिकारैः परिष्क्रियते रूपवद्द्रव्य प्रत्यक्षं प्रति महत्त्वे सति उद्भूत रूपस्य यथा कारणत्वं स्वीक्रियते, अर्थात यस्मिन् द्रव्ये महत्ता अस्ति उद्भूत रूपवत्ता च अस्ति, तत्र महत्त्वे सति उद्भूत रूपवत्वस्य कारणत्व स्वीकारात् अंधकारे यद्यपि उद्भूत रूपवत्वम् अस्ति इति भवद्भिः प्रतिपादितं, तथापि एतत् कारणम् अतिरिच्य आलोकसापेक्ष्य चक्षुषः अपि कारणत्वम् अस्माभिः स्वीक्रियते। यदि आलोकसापेक्ष्य चक्षु न स्यात् तर्हि घटादौ रूपस्य विद्यमानत्वेपि रूपवद् घटात्मक द्रव्यस्य प्रत्यक्षं भवितुं नार्हति इति धिया आलोकसापेक्ष्य चक्षुषः अपि कारणत्वम् अस्माभिः स्वीक्रियते। तर्हि आलोकसापेक्ष्य चक्षुषा अंधकारस्य प्रतीतिः न भवति। अतएव तेजरूप द्रव्यस्य स्वीकारात् तदभावत्वेनैव अंधकारस्य ग्रहणं भवितुम् अर्हति इति कृत्वा अंधकारस्य द्रव्यांतरत्वं नास्ति। यदि नैयायिकैः उच्यते अंधकारः कीदृशः आलोकाभावरूपः, तथैव भट्टप्रस्थानेपि इत्थं वक्तुं शक्यते। तत्र आलोकः कीदृशः अर्थात तेजद्रव्यं कीदृशम् अंधकार भावरूपमेव भवतु, अत्र का विनिगमना अस्ति। तदर्थं नैयायिके उच्यते यदि अंधकारस्य द्रव्यत्वेन ग्रहणं स्यात् तेजसः द्रव्यत्वेन ग्रहणं यदि न स्यात् तर्हि उष्णस्पर्शस्य आश्रयत्वेन किमपि द्रव्यांतरं कल्पनीयं भवति। परन्तु उष्णस्पर्शाश्रयत्वेन तेजसो द्रव्यांतरत्वं तु सर्वजन प्रसिद्धं विद्यते। अतः तेजस द्रव्यांतरत्व कल्पनेनैव उष्णस्पर्शाश्रयत्वमपि संगच्छते। अतः तेजसो द्रव्यांतरत्व स्वीकारात् तेज अभाव रूपेणैव अंधकारस्य ग्रहीतुं शक्यते। अतः अंधकारस्य ग्रहणं भवितुम् अर्हति। अतः अंधकारस्य द्रव्यांतरत्वे प्रमाणं नास्ति इति। पुनः उच्यते अस्तु भवतां मते तु अंधकारस्य द्रव्यांतरत्वं, परन्तु तद्द्रव्यम् आलोकसापेक्ष चक्षुषा कदापि ग्रहणं भवितुं नार्हति। आलोक निरपेक्ष चक्षुषा एव अंधकारस्य ग्रहणं भवति, परन्तु रूपवद्द्रव्य प्रत्यक्षे आलोकसापेक्ष चक्षुषः कारणत्वात् तादृशकारणेन अंधकारस्य प्रतीतिः कदापि भवितुं नार्हति कृत्वा अंधकारस्य द्रव्यांतरत्वं नास्ति, अपितु अंधकारः तेजो अभावस्वरूप एव इति कृत्वा वैशेषिकैः नैयायिकैश्च अंधकारस्य द्रव्यांतरत्वम् अपाकृतम्। एवञ्च तत्र द्रव्य निरूपणानन्तरम् अस्माभिः वक्तुं शक्यते न्याय वैशेषिक प्रस्थाने पृथ्वी जल तेज वायु आकाश काल दिगात्म मनोभेदात् नवद्रव्याणि प्रसिद्धान्ति सन्ति, तत्र कापि विप्रतिपत्तिरपि नास्ति। अतः नवद्रव्यत्ववाद एव स्वीकार्यः। तत्र खित्यप्तेजमरुव्यम कालदिग्देहिनो मनः द्रव्याणि इत्यत्र नवसंख्याया ग्रहणं किमर्थं कृतम् इति जिज्ञासायाम् इदमपि वक्तुं शक्यते। न्यूनातिरिक्त संख्या व्यवच्छेदार्थं तत्र नवसंख्याया ग्रहणम्, अर्थात एतत् न्यूनं द्रव्यं मा भवेत् एतत् अधिकं द्रव्यं च मा भवेत्, एतदर्थं तत्र नवसंख्याया ग्रहणं भवति। एवञ्च तत्र व्याप्ते लाभाय अपि द्रव्यत्वं पृथिव्यादि नवमान्यतमत्व व्याप्यम इत्यादि
व्याप्ति लाभाय अपि तत्र नवसंख्याया ग्रहणं भवति इति तत्र तार्किकैः प्रपंचितम्। तर्हि द्रव्यलक्षण निरूपणानन्तरं द्रव्यत्व जातेः सिद्ध्यनन्तरं च तत्र अवसर विद्यते गुणस्वरूप निरूपणार्थम् अस्माभिः प्रयासः क्रियते। तत्र आदौ विश्वनाथ पंचानन भट्टाचार्यै द्रव्य निरूपणानन्तरं गुणस्य द्वितीय पदार्थस्य निरूपणं कृतं। तत्रापि तैः आदौ विभाग एव प्रदर्शितः, परन्तु तत्र गुणसामान्यलक्षणं किं भवति इति जिज्ञासायाम् इत्थं वक्तुं शक्यते। गुणत्व जातिमत्वं गुणसामान्यलक्षणं भवितुमर्हति, अथवा कर्मभिन्नत्वे सति असमवायिकारणत्वं गुणसामान्यलक्षणं भवितुमर्हति, उत द्रव्य कर्म भिन्नत्वे सति सत्तावत्वं गुणसामान्यलक्षणं भवितुम् अर्हति। तत्र गुणभेद विषये एवं गुणत्व जाति सिद्धि विषये वैशेषिकैः गुणत्व जाति सद्भावे अनुमानमेव प्रमाणं प्रदर्श्यते। तत्र वैशेषिकाः इत्थं प्रतिपादयन्ति, अथ द्रव्याश्रिता ज्ञेया निर्गुणा निष्क्रिया गुणाः। द्रव्य कर्म भिन्नत्वे सति सामान्यवती या कारणता सा किंचित धर्मावच्छिन्ना कारणतात्वात् एतादृशानुमानेन तत्र गुणत्व जाति सिद्धिर्भवति। एतद् विषयकं विवेचनं तु गुण प्रकरणे भट्टाचार्यैः प्रपंचितम्। अत्र तु पदार्थोद्देशक्रमे तु आदौ तैः गुणस्य विभागः प्रदर्शितः। तथा उक्तम्, अथ गुणा रूपं रस गंधस्तथा परम स्पर्श संख्या परिमिति पृथक्त्वं च तथा परम संयोगश्च विभागश्च परत्वं च परत्वकम् बुद्धि सुखम दुःखम इच्छा द्वेष यत्न गुरुत्वकम् द्रवत्वं स्नेह संस्कारा बदृष्टं शब्द एव च। अनेन प्रकारेण चतुर्विंशति संख्याकानां गुणानां निर्वचनं तैः अत्र उपस्थापितम्। तत्र इदम् अवधातव्यम्, वैशेषिक सूत्रकारैः रूपम् आरभ्य प्रयत्नं यावत् आदौ कंठेन सप्तदश गुणानां निर्वचनं कृतं, तदनन्तरं तु द्रवत्व गुरुत्वम् आहत्य सप्तगुणानां तु चकारेण सूत्रकारैः प्रतिपादितं। तथा च सूत्रं विद्यते रूपरस गंधस्पर्शा संख्या परिमाणानि पृथक्त्वं संयोग विभाग परत्वापरत्वे बुद्धया सुख दुःखे इच्छादेशो प्रयत्नाश्च गुणाः इति विभाग सूत्रे सप्तदश कंठेन उक्तः। च शब्देन अर्थात सूत्रस्थ च शब्देन गुरुत्व द्रवत्व स्नेह संस्कार धर्म अधर्म शब्दः समुच्चितः। ते च सर्वे मिलित्वा चतुर्विंशति गुणाः इह व्यवहृता। एतेन ज्ञायते वैशेषिक सूत्रकारैः आदौ सप्तदश गुणानां सूत्रमुखेन उक्तं। सूत्रेषु प्रविष्टः जो ही च शब्द तत्र च शब्देन अन्येषां सप्तगुणानां तैः उल्लेखः कृतः। सर्वम् आहत्य चतुर्विंशति गुणाः वैशेषिक तंत्रे प्रसिद्धाः सन्ति। अतएव चतुर्विंशति संख्याकं गुणम् आहत्य विश्वनाथ पंचानन भट्टाचार्यैरपि अत्र कारिकामुखेन चतुर्विंशति संख्यात्मकानां गुणानां निर्वचनं कृतम्। अथ गुणा रूपं रसो गंधस्तथा परम स्पर्श संख्या परिमितिः पृथक्त्वं च तथा परम संयोगश्च विभागश्च परत्वं च परत्वकम् बुद्धि सुखम दुःखम इच्छा द्वेष यत्न गुरुत्वकम् द्रवत्वं स्नेह संस्कारा अदृष्टं शब्द एव च। एषु चतुर्विंशति गुणेषु केचन गुणाः सामान्य गुणाः भवन्ति, केचन गुणाः विशेष गुणाः भवन्ति, केचन द्विन्द्रिय ग्राह्या, केचन च बाह्य एकैकेन्द्रिय ग्राह्या, केचन च मूर्त गुणाः, केचन अमूर्त गुणाः, केचन मूर्तामूर्त गुणाश्च भवन्ति इति गुण प्रकरणे तैः उद्घोषितम्। तत्र विशेष गुणाः के भवन्ति इति जिज्ञासायां गुण प्रकरणे तैः प्रतिपादितं। बुद्ध्यादि षटकं स्पर्शान्ताः स्नेह सांसिद्धिको द्रवः अदृष्ट भावना शब्दः अमी वैशेषिका गुणः। एवंच सामान्य गुण विषये तैः इत्थं प्रतिपादितं। संख्यादि अपरत्वान्तो द्रव सांसिद्धिकोस्तथा
गुरुत्ववेगौ सामान्य गुणा एते प्रकृतिताः मूर्त गुण विषय तै इत्थं प्रपंचितं रूपं रस स्पर्श गंधौ परत्वम अपरत्वकम द्रवत्व स्नेह वेगाश्च मता मूर्त गुणा अमी अनेन प्रकारेण तै उक्तं तत्र के अमूर्त गुणा भवन्ति जिज्ञासाय मुच्यते धर्माधर्मो भावना च शब्द बुद्ध्यादयोपि च एते अमूर्त गुणा सर्वे विद्वद्भिः परिकीर्तिता तत्र इंद्रिय ग्राह्य गुणा के भवन्ति जिज्ञासाय मुच्यते संख्यादि अपरत्वान्तो द्रवत्वं स्नेह च एते तु इंद्रिय ग्राह्या बाह्य एकैक इंद्रिय ग्राह्य गुणा के भवन्ति जिज्ञासाय मुच्यते अथ स्पर्शांत शब्दकाः बाह्यैकैक इंद्रिय ग्राह्यः अनेन प्रकारेण गुणानां वर्गीकरणं तैः कृतम् एवञ्च गुणनिरूपणानन्तरं तैः पुनः कर्मस्वरूपं निरूपितं तत्रापि तैः आदौ कर्मविभागः प्रदर्शितः तथा च तैः तत्र कारिकामुखेन उद्घोषितम् उत्क्षेपणं ततोपक्षेपणम् आकुञ्चनं तथा प्रसारणं गमनं च कर्माण्येतानि पञ्च च परन्तु तत्र कर्म पदार्थस्य किं स्वरूपम् इति जिज्ञासायाम् इत्थं वक्तुं शक्यते कर्मत्व जातिमत्वं कर्म सामान्य लक्षणम् अथवा गुणभिन्नत्वे सति असमवायि कारणत्वं कर्म सामान्य लक्षणम् अथवा द्रव्य गुणभिन्नत्वे सति सत्तावत्वं कर्म सामान्य लक्षणम् अथवा इत्थमपि वक्तुं शक्यते संयोग भिन्नत्वे सति संयोगासमवायि कारणत्वं कर्म सामान्य लक्षणमिति तच्च कर्म पदार्थः पंचविधा भवति उत्क्षेपण अपक्षेपण आकुंचन प्रसारण गमन भेदात् तथा च तैः कारिकायामपि उद्घोषितम् उत्क्षेपणं तथापक्षेपणम् आकुंचनं तथा प्रसारणं गमनं च कर्माण्येतानि पञ्च च पंचकर्माधिकतया गमनादिकमपि कर्म संज्ञां लभते तद नोक्तमिति यदि न्यूनता इति वक्तुं शक्यते तदपि नैव युक्तं भ्रमणं रेचनम् इत्यादिकं यत् कर्म विद्यते तत्तु गमनादौ एव अंतर्भूतं भवति अतएव तैः कारिकामुखेन उक्तं भ्रमणं रेचनं स्यन्दनोर्ध्वजलनमेव च तिर्यग्गमनमप्यत्र गमनादेव लभ्यते एतेन ज्ञायते पंचकर्माधिकतया यदि भ्रमणादीनां कर्मान्तरत्वम् अस्माभिः कल्प्यते तद न युक्तं तेषां कर्मणां तु अत्रैव गमने एव अंतर्भाव भवति इति कृत्वा पंच एव कर्माणि वैशेषिकतन्त्रे प्रसिद्धानि सन्ति अनेन प्रकारेण अस्माभिः अद्य अस्मिन् पाठ्यक्रमे आदौ द्रव्यस्य सामान्यलक्षणम् उपपादितं तच्च सामान्यलक्षणं समवायिकारणत्वं द्रव्यत्व जातिमत्वं वा द्रव्य सामान्य लक्षणमिति अवधारितं तत्र द्रव्यत्व जाति सिद्धौ यद् मुक्तावलिकारैः अनुमानं प्रदर्शितं तदपि अत्र उपस्थापितम् एवञ्च तत्र तमसो द्रव्यांतरत्वं यद् भट्टैः स्वीकृतं तत्र स्वीकारे का युक्ति तस्य कथं न्याय वैशेषिक तंत्र दिशा निराकरणं भविष्यति तदपि अत्र अस्माभिः उपस्थापितम् एवञ्च द्रव्याणां जो विभागः आचार्यैः प्रदर्शितः तदपि अत्र उपस्थापितम् अनेन क्रमेण गुणस्य सामान्यलक्षणं गुणत्वजातिमत्वम् उत वा कर्मभिन्नत्वे सति असमवायिकारणत्वम् इति गुणसामान्यलक्षणं प्रदर्शितं तत्र गुणलक्षण विवेचनावसरे गुणत्व जाति सिद्धौ यद अनुमान मुक्तावलिकारे गुण प्रकरणे प्रदर्शितं तदपि अत्र संकेत रूपेण उपस्थापितं गुणानां विभाग विषये सूत्रकारे यथा उपस्थापितं तत्कथं स्वीकृत्य अत्र मुक्तावलिकारे ही कारिकामुखेन 24 गुणानां निर्वचनं कथं कृतं तदपि उपस्थापितम् अनेन क्रमेण तत्र कर्म सामान्य लक्षणं कर्म विभाग प्रदर्शनं च अस्माभिः कृतम् अतः एतादृशं तत्त्वम् अत्र उपस्थाप्य अत्रैव विरमामि। धन्यवादः। नमो नमः।